एकू नमस्कारङ्गातीरनिलयं mm. सद्भक्तहृदयादीशं श्रीपूजितम् मन्त्रालय पुरनिवासं वन्दे श्रीराघवेन्द्र गुरुसार्वभौमम् वन्दे श्रीराघवेन्द्र गुरुसार्व गुरुविना महिमया मन्त्राक्षते बेळगितु इवाळनु मन्त्रालयश्रीगुरुरायरा पुण्यक्षेत्रदी गुरुविना महिमया मन्त्राक्षते बाळनु मन्त्रलय श्री ई पुण्यक्षेत्रदी यतिराघवेन्द्र गुरुराघवेन्द्र क्षरणादिनिनपादके बकुतरा हृदयेन्द्र वरनीडो वरदेन्द्र चन्द्रने पापमन्सु ओ गुर्वे कलियुगद कामधे कहि नोवीमरेसु ईबाळमुन्नसु दयतोरो कल्पते श्री श्रीकरुण श्रीगुरुरयशुभदालय पापमन्सु ओ गुर्वे कलियुगद कामधेनु कहि नोवीमसु बाळमुन्नडसु दयतोरो कल्पतरुवे श्री कल्पर्वे श्रीगुरुना भक्तिे नम श्रीरक्षय सत्यदी अभयवानीरु गुरुवे गुरुविना महिमया मन्त्राक्षसे बेळगितु ईपाळनू मन्त्रालयश्रीगुरुरायरा यी, गुरु यी पुण्यक्षेत्रदीयतिराघवेन्द्रा गुरुराघवेन्द्रा शरणादिनि न पादके ಭುತರ ಹೃದಯೇಂದ್ರ ವರ ನೀಡ ವರದೇಂದ್ರ ಮಂತ್ರಾಲಯ ಚಂದ್ರನೇ ಮನವೆಂಬ ಮಂದಿರದಿ ಮನೆ ಮಾಡಿ ನೀ ನೆಲೆಸು ಓ ಎನ್ನ ಯೋಗೀಂದ್ರನೇ ಬದುಕೆಂಬ ಬಂಧನದಿ ಭಯ ನೀವು ಶ್ರೀ ಗುರುವೆ ಭಕ್ತ ಜನ ದೇವೇಂದ್ರನೇ मन्त्रलय श्रीकरुण मने माडि मिरदि मनेसु ओ एीन्द्रने बदुकेम्ब बन्धनदि भयनीगु श्रीगुर्वे भक्तजन देवेन्द्रने आयुगत प्रह्लादरे ತೀರ್ಥರೇ ನರಹರಿಯ ಪ್ರಿಯರಾಯರು ಆ ಯುಗದ ಪ್ರಹ್ಲಾದರೆ ಈ ಯುಗದ ಗುರುರಾಯರು ಕಲಿಯುಗದ ತೀರ್ಥರೇ ನರಹರಿಯ ಪ್ರಿಯರಾಯರು महिमया मन्त्राक्षते बाळनु मन्त्रालय गुरुरायरा ई पुण्यक्षेत्रदी यतिराघवेन्द्र गुरुराघवेन्द्र शरणादे निनपादके भकुतरा हृदयेन्द्र वरनीडो वरदेन्द्र मन्त्रालय चन्द्रने भकुतरा हृदयेन्द्र वरनीडो वरदेन्द्र मन्त्रालय चन्द्रने मन्त्रालय चन्द्रने गुरो राघवेन्द्र हरेष्